नमः कृष्णाय नीलाय शितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः नमो नीमांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदरभयाकृते नम पुष्कलगात्राय स्थूलरोगणे तवै नमः नमो दीर्घाय शुष्काय कालदंष्टनमस्तुते नमस्ते कोटराक्षाय दुर्निरीक्षाय वै नमः नमो घोराय रौद्राय भीषणाय कपालिने नमस्ते सर्वभक्षाय बलिमुख नमोऽस्तु ते सूर्यपुत्र नमस्तेस्तु भास्करीभयदाय च नमस्ते नमस्तेस्तु संवर्धक नमस्तु ते नमो मन्दगते तुभ्यं निशिशाय नमोस्तु ते तपसा तदेहाय नित्यं योगरताय च नमो नित्यं सुधार्ताय न तृप्ताय च वै नमः ज्ञानचक्षुर्नमस्ते स्तु च सूनवे तुष्टो ददसि वैराज्यं रुष्टो हरसि तत्क्षणात् देवसुरमनुषश्च सिद्धविद्याधरोरगः त्वयाभिलोकिताः सर्वे नाशं यान्ति प्रसाद कुरु मे सौरे वरदो भवभास्करे एवं सुत सदा सौरे ग्रहराजो महाबला